ब्रह्म ज्ञानावली माला असंगोहम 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 पुनः पुनः सच्चिदानंद रूपो नित्यशुद्ध विमुक्तोहम् निराकारोहम् अव्ययः भूमानन्दस्वरूपोहम् अहमेवामव्ययः नित्योहम् निरवद्योहम् निराकारोऽहमच्युतः परमानन्दरूपोऽहम् अहमेवाहमव्ययः शुद्धचैतन्यरूपोऽहम् आत्मा अखण्डानन्दरूपोऽहम् अहमेवामव्ययः प्रत्यक्चैतन्यरूपोऽहम् शान्तोऽहम् प्रकृतेः परः शाश्वतानन्दरूपोऽहम् अहमेवामव्ययः तत्त्वातीतः परात्माहम् मध्यातीतः परशिवः मायातीतः परञ्ज्योतिः अहमेवामव्ययः नानारूपव्यतीतोऽहम् चिदाकारोऽहमच्युतः सुखरूपस्वरूपोऽहम् अहमेवामव्ययः माया तत्कार्यदेहादि मम नास्त्येव सर्वदा स्वप्रकाशैकरूपो गुणत्रयव्यतीतोऽहम् ब्रह्मादीनां च साक्ष्यहम् अनन्तानन्दरूपोऽहम् अहमेवामव्ययः अन्तर्यामि स्वरूपोऽहम् सर्वगोऽस्म्यहम् परमात्मस्वरूपोऽहम् अहमेवामव्ययः निष्कलोऽहम् निष्क्रियोऽहम् सर्वात्माद्यः सनातनः अपरोक्षस्वरूपोऽहम् अहमेवामव्ययः द्वन्द्वादिसाक्षिरूपोऽहम् अचलोऽहम् सनातनः सर्वसाक्षिस्वरूपोऽहम्
विज्ञान घनये वच अकर्ता हम अभोक्ता हम अहमेवामुय निराधार स्वरूपो हम सर्वाधारो हमेव च आप्तकाम स्वरूपो तापत्रय विनिर्मुक्तः देहत्रय विलक्षणः अवस्थात्रय साक्ष्यस्मि च अहमेवामुयः दृग्दृश्यौ द्वौ पदार्थौ स्तः परस्पर विलक्षणो दृग्ब्रह्म दृश्यं मायेति सर्ववेदान्तडिण्डिमः अहं साक्षीति यो विद्यात् विवेच्यैवं पुनः पुनः स एव मुक्तः सह विद्वान् इति वेदान्तडिण्डिमः घटकुड्यादिकं सर्वं मृत्तिकामात्रमेव च तद्वद्ब्रह्म जगत्सर्वम् इति वेदान्तडिण्डिमः ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः अनेन वेद्यं सच्छास्त्रम् इति वेदान्तडिण्डिमः अन्तर्ज्योतिर्बहिर्ज्योतिः प्रत्यग्ज्योतिः परात्परः ज्योतिर्ज्योतिः स्वयं ज्योतिः आत्मज्योतिश्शिवोऽस्म्यहम् ज्योतिर्ज्योतिस्वयं ज्योतिः आत्मज्योतिश्शिवोऽस्म्यहम् ज्योतिर्ज्योतिस्वयं ज्योतिः आत्मज्योतिश्शिवोऽस्म्यहम् सकृच्छ्रवणमात्रेण ब्रह्म ज्ञानं यतो भवेत् ब्रह्मज्ञानावलीमाला सर्वेषां मोक्षसिद्धये इति आदिशङ्कराचार्यविरचितम् ब्रह्मज्ञानावलीमाला सम्पूर्णम् ॐ तत्सत्।